नारायणीयं दशकं 22 अजामिलो नाम महीसुरः पुरा चरन् विभो धर्मपथान् गृहाश्रमी गुरोर्गिराकाननमेत्य दृष्टवान् सुदृष्टशीलां कुलटां मदाकुलां स्वतः प्रशान्तोऽपि तदा हृताशयः स्वधर्ममुत्सृज्य तया समारमन् अधर्मकारी दशमी भवन् पुनः दधौ भवन्नामयुते सुते रतिं समृत्युकाले यमराजकिङ्करान् भयङ्करान् त्रीनभिलक्षयन् भिया पुरा मनाक्त्वस्मृतिवासना बलात् जुहावनारायणनामकं सुतं दुराशयस्यापि तदास्य निर्गता त्वदीयनामाक्षरमात्रवैभवात् पुरोभिष्पेतुर्भवदीयपार्षदाः चतुर्भुजाः पीतपटा मनोहराः अमुञ्च सम्पास्य विकर्षतो भटान् विमुञ्चतेत्यारुरुधुर्बलादमी निवारितास्ते च भवज्जनैस्तदा तदीयपापं निखिलं न्यवेदयन् भवन्तु पापानि कथन्तु निष्कृते कृतेऽपि बोदण्डनमस्ति पण्डिताः न निष्कृतिः किं विदिता भवादृशाम् इति प्रभो त्वत्पुरुषा बभाषिरे श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्तसेवा तु निकृतं यतन्ति द्वयि मिति प्रभो त्वत्पुरुषा बभाषिरे अनेन भोजन्म सहस्रकोटिभिः कृतेषु पापेष्वपि निष्कृतिः कृता यदग्रहीन्नाम भयाकुलो हरेः इति प्रभो त्वत्पुरुषा बभाषिरे नृणाम बुद्ध्यापि मुकुन्दकीर्तनं दहत्यघौगान् महिमास्य तादृशः यथाग्निरेधांसि यथौषधं गदाम् इति प्रभो त्वत्पुरुषा बभाषिरे इति रीतैर्याम्य भटैरपाश्रुते भवद्भटानां च गणे तिरोहिते भवत्स्मृतिं कञ्चन कालमाचरन् भवत्पदं प्राप्ति भवद्भटैरसौ स्वकिं करावेदन शङ्कितो यमः स्वदङ्घ्रिभक्तेषु न गम्यतामिति स्वकीयभृत्या न शिशिक्षदु क्षदुच्चकैः सदेव वातालयनाथ पाहि मां श्रीहरये नमः नारायण अखिल गुरो भगवन् नमस्ते।